श्री नागेश्वर स्तुतिः। यो देवः सर्वभूतानामात्मा ह्याराध्य एव च गुणातीतो गुणात्मा च समे नागः प्रसीदतु। हृदयस्थोऽपि दूरस्थः मायावी सर्वदेहिनां योगिनां चित्तगम्यस्तु समे नागः प्रसीदतु। सहस्रशीर्षः सर्वात्मा सर्वाधारः परः शिवः महावीशस्य जनकः समे नागः प्रसीदतु। काद्रवेयो महासत्त्वः कालकूटमुखाम्बुजः सर्वाभीष्टप्रदो देवः समे नागः प्रसीदतु। पातालनीलयो देवः पद्मनाभसुखप्रदः सर्वाभीष्टप्रदो यस्तु समे नागः प्रसीदतु। नागनारीरतो दक्षो नारदादिसुपूजितः सर्वारिष्टहरो यत्सु समे नागः प्रसीदतु। पृदाकुदेवः सर्वात्मा सर्वशास्त्रार्थपारगः प्रारब्धपापहन्ता च समे नागः प्रसीदतु। लक्ष्मीपतेः सर्पयङ्कः शम्भोः सर्वाङ्गभूषणः यो देवः पुत्रदो नित्यं समे नागः प्रसीदतु। फणीशः परमोदारः शापपापनिवारकः सर्वपापहरो यस्तु समे नागः प्रसीदतु। सर्वमङ्गलदो नित्यं सुखदो भुजगेश्वरः यशः कीर्तिं च विपुलां श्रियमायुः प्रयच्छतु। मनोवाक्कायजनितं जन्म जन्मान्तरार्जितं यत्पापं नागदेवेश विलयं यातु सम्प्रति। नीरोगं देहपुष्टिं च सर्ववश्यं धनागमं पशुधान्याभिवृद्धिं च यशोवृद्धिं च शाश्वतं परवाक्स्तम्भिनीं विद्यां वाग्मित्वं सूक्ष्मबुद्धितां पुत्रं वंशकरं श्रेष्ठं देहि मे भक्तवत्सल। इति श्रीनागेश्वरस्तुतिः।